नमस्ते प्रिय प्रेक्षकाः। अत्र कल्याणवर्मणः सारावल्याः सप्तदशाध्यायात् समुद्धृतः चतुर्ग्रह योगनिरूपणविषयमेव अहमत्र चर्चां करोमि। अत्र चतुर्ग्रहयोगचर्चाविषये आगताः ग्रहाः अपि भवन्तः शृण्वन्तु। अत्र त्रयः शुभग्रहाः, एकः पापग्रहः च तत्र आगच्छति। अत्र शुभग्रहेषु बुधगुरुशुक्राः एव शुभग्रहाः। पापग्रहस्य अंगारकः आरः अथवा वक्रः कुजः एतानि सर्वाण्यपि कुजस्य पर्यायपदवाचकानि भवन्ति। अत्र योगेऽस्मिन् जातः पुमान् कीदृशः भवति इति कल्याणवर्मा सविशदं प्रतिपादयति। योगेऽस्मिन् प्रथमपादश्लोकस्य एकं वाक्यं समीचीनं न भवति, असमीचीनं भवति। ततः परं सर्वे पदाः समीचीनरीत्या एव आचार्येण अत्र वर्ण्यते। स्त्रीकलहरुचिः धनवान् पूज्यो लोके च शीलसम्पन्नः भवति पुमान् निरुजतनुः बुधारगुरुभार्गवे सहितः। अत्र योगेऽस्मिन् जातः नरः कीदृशः भवति? सः स्त्रीकलहरुचिः भवति। स्त्रीभिः सह कलहे तल्परः भवति अयं नरः। सः स्त्रीभिः साकं कलहायमानः एव वर्तते। पुनः सः धनवान् भवति। धनमस्य अस्ति इति धनवान्, सः धनिकः भवति, सम्पन्नः भवति इत्यर्थः। पुनः सः लोके पूज्यः भवति। सः जनाः तं पूजयन्ति। सः पूजनीयः भवति समाजे, समूहे, जनमध्ये इत्यर्थः। पुनः सः शीलसम्पन्नः भवति। सः शीले सम्पन्नः भवति, शीलसम्पन्नः भवति। सः सद्गुणशीलयुक्तः भवति इत्यर्थः। पुनः सः निरुजतनुः भवति। निर्गतः रुजः यस्मात् सः निरुजः, सः आरोगी भवति इत्यर्थः। निरुजं तनुः यस्य सः निरुजतनुः, सः अरुग् भवति अथवा निरुग् भवति इत्यर्थः। अत्र योगेऽस्मिन् समीचीनत्वम् असमीचीनत्वं च द्रष्टुं शक्यते। तथापि स्त्रीभिः सह कलहायमानः इति विषयः अत्र समीचीनविषयः नास्ति। अतः परं सर्वेपि समीचीनविषयाः एव भवन्ति। धन्यवादः।